अथाष्टादशाधिकशततमः सर्गः। सा त्वेव मुक्ता वैदेही त्वनसूयानसूयया प्रतिपूज्य वचो मन्दम् प्रवक्तुमुपचक्रमे। नैतदाश्चर्यमार्यायाम् यन्माम् त्वमनुभाषसे विदितम् तु ममाप्येतद्यथा नार्याः पतिर्गुरुः। यद्यप्येष भवेद्भर्ता अनार्यो वृत्तिवर्जितः अद्वैधमत्र वर्तव्यम् तथाप्येष मया भवेत्। किम् पुनर्यो गुणश्लाघ्यः सानुक्रोशो जितेन्द्रियः स्थितानुरागो धर्मात्मा मातृवत्पितृवत्प्रियः। याम् वृत्तिम् वर्तते रामः कौसल्यायाम् महाबलः तामेव नृपनारीणामन्यासामपि वर्तते। सकृद्दृष्टा स्वपि स्त्रीषु नृपेण नृपवत्सलः मातृवद्वर्तते वीरो मानमुत्सृज्य धर्मवित्। आगच्छन्त्याश्च विजनम् वनमेवम् भयावहम् समाहितम् हि मे श्वश्र्वा हृदये यत्स्थिरम् मम पाणिप्रदानकाले च यत्पुरा त्वग्निसन्निधौ। अनुशिष्टम् जनन्या मे वाक्यम् तदपि मे धृतम् न विस्मृतम् तु मे सर्वम् वाक्यैः स्वैर्धर्मचारिणी। प्रतिशुश्रूषणान्नार्यास्तपो नान्यद्विधीयते सावित्री प्रतिशुश्रूषाम् कृत्वा स्वर्गे महीयते। तथा वृत्तिश्च याता त्वम् प्रतिशुश्रूषया दिवम् वरिष्ठा सर्वनारीणामेषा च दिवि देवता। रोहिणी न विना चन्द्रम् मुहूर्तमपि दृश्यते। एवम् विधाश्च प्रवरा स्त्रियो भर्तृदृढव्रताः देवलोके महीयन्ते पुण्येन स्वेन कर्मणा। ततो नसूया सम्भृष्टा श्रुत्वोक्तम् सीतया वचः शिरसाघ्राय चोवाच मैथिलीम् हर्षयन्त्युत। नियमैर्विविधैराप्तम् तपो हि महदस्ति मे तत्संश्रित्य बलम् सीते छन्दये त्वाम् शुचिव्रते। उपपन्नम् च युक्तम् च वचनम् तव मैथिली प्रीता चास्म्युचिताम् सीते करवाणि प्रियम् च किम्। तस्यास्तद्वचनम् श्रुत्वा विस्मिता मन्दविस्मया कृतमित्यब्रवीत् सीता तपोबलसमन्विता। सा त्वेव मुक्ता धर्मज्ञा तया प्रीततराभवत् सफलम् च प्रहर्षन्ते हन्त सीते करोम्यहम्। इदम् दिव्यम् वरम् माल्यम् वस्त्रमाभरणानि च अङ्गरागम् च वैदेहि महार्हमनुलेपनम्। मया दत्तमिदम् सीते तव गात्राणि शोभयेत् अनुरूपमसङ्क्लिष्टम् नित्यमेव भविष्यति। अङ्गरागेण दिव्येन लिप्ताङ्गी जनकात्मजे शोभयिष्यसि भर्तारम् यथा श्रीर्विष्णुमव्ययम्। सा वस्त्रमङ्गरागम् च भूषणानि स्रजस्तथा मैथिली प्रतिजग्राह प्रीतिदानमनुत्तमम्। प्रतिगृह्य च तत्सीता प्रीतिदानम् यशस्विनी। श्लिष्टाञ्जलिपुटा धीरा समुपास्ततपोधनाम् तथा सीतामुपासीना मनसूया दृढव्रता। वचनम् प्रष्टुमारेभे कथाम् काञ्चिदनुप्रियाम् स्वयंवरे किल प्राप्ता त्वमनेन यशस्विना। राघवेणेति मे सीते कथा श्रुतिमुपागता ताम् कथाम् श्रोतुमिच्छामि विस्तरेण च मैथिली। यथाभूतम् च कार्त्स्येन तन्मे त्वम् वक्तुमर्हसि। एवमुक्ता तु सा सीता तापसीम् धर्मचारिणीम् श्रूयतामिति चोक्त्वा वै कथयामास ताम् कथाम्। मिथिलाधिपतिर्वीरो जनको नाम धर्मवित् क्षत्रकर्मण्यभिरतो न्यायतः शास्ति मेदिनीम्। तस्य लाङ्गलहस्तस्य कृशतः क्षेत्रमण्डलम् अहम् किलोत्थिता भित्त्वा जगती नृपतेः सुता। समाम् दृष्ट्वा नरपतिर्मुष्टिविक्षेप तत्परः पांसु गुण्ठित सर्वाङ्गीम् विस्मितो जनकोऽभवत्। अनपत्येन च स्नेहादङ्कमारोप्य च स्वयम् ममेयम् तनयेत्युक्त्वा स्नेहो मयि निपातितः। अन्तरिक्षे च वागुक्ता प्रतिमा मानुषी किल
एवमेतन्नरपते धर्मेण तनया तव ततः प्रहृष्टो धर्मात्मा पिता मे मिथिलाधिपः अवाप्तो विपुलामृद्धिम् मामवाप्य नराधिपः दत्ता चास्मीष्टवद्देव्यै ज्येष्ठायै पुण्यकर्मणे तया सम्भाविता चास्मि स्निग्धया मातृसौहृदात् पतिसंयोगसुलभम् वयो दृष्ट्वा तु मे पिता चिन्तामभ्यगमद्दीनो वित्तनाशादिवाधनः सदृशाच्चापकृष्टाच्च लोके कन्यापिता जनात् प्रदर्शनमवाप्नोति शक्रेणापि समो भुवि ताम् धर्षणामदूरस्थाम् सन्दृश्यात्मनि पार्थिवः चिन्तार्णवगतः पारम् नाससादाप्लवो यथा अयोनिजाम् हि माम् ज्ञात्वा नाध्यगच्छत्स चिन्तयन् सदृशम् चाभिरूपम् च महीपालः पतिम् मम तस्य बुद्धिरियम् जाता चिन्तयानस्य सन्ततम् स्वयंवरम् तनूजाया करिष्यामीति धर्मतः महायज्ञे तदा तस्य वरुणेन महात्मना दत्तम् धनुर्वरम् प्रीत्या तूणी चाक्षय्यसायकौ असञ्चाल्यम् मनुष्यैश्च यत्नेनापि च गौरवात् तन्न शक्ता न मयुतुम् स्वप्नेष्वपि नराधिपाः तद्धनुः प्राप्य मे पित्रा व्याहृतम् सत्यवादिना समवाये नरेन्द्राणाम् पूर्वमामन्त्र्य पार्थिवान् इदम् च धनुरुद्यम्य सज्जम् यः कुरुते नरः तस्य मे दुहिता भार्या भविष्यति न संशयः तच्च दृष्ट्वा धनुश्रेष्ठम् गौरवाद्गिरिसन्निभम् अभिवाद्य नृपा जग्मुरशक्तास्तस्य तोलने सुदीर्घस्य तु कालस्य राघवोऽयम् महाद्युतिः विश्वामित्रेण सहितो यज्ञम् द्रष्टुम् समागतः लक्ष्मणेन सह भ्रात्रा रामः सत्यपराक्रमः विश्वामित्रस्तु धर्मात्मा मम पित्रा सुपूजितः प्रोवाच पितरम् तत्र राघवौ रामलक्ष्मणौ सुतो दशरथस्येमौ धनुर्दर्शनकाङ्क्षिणौ धनुर्दर्शय रामाय राजपुत्राय दैविकम् इत्युक्तस्तेन विप्रेण तद्धनुः समुपानयत् तद्धनुर्दर्शयामास राजपुत्राय दैविकम् निमेषान्तरमात्रेण तदानम्य महाबलः ज्याम् समारोप्य झटिति पूरयामास वीर्यवान् तेनापूरयता वेगान् मध्ये भग्नम् द्विधा धनुः तस्य शब्दो भवद्भीमः पतितस्याशनेर्यथा ततोऽहम् तत्र रामाय पित्रा सत्याभिसन्धिना उद्यता दातुमुद्यम्य जलभाजनमुत्तमम् दीयमानान्न तु तदा प्रतिजग्राह राघवः अविज्ञाय पितुश्छन्दमयोध्याधिपतेः प्रभोः ततः श्वशुरमामन्त्र्य वृद्धम् दशरथम् नृपम् मम पित्रा त्वहम् दत्ता रामाय विदितात्मने मम चैवानुजा साध्वी ऊर्मिला शुभदर्शना भार्यार्थे लक्ष्मणस्यापि दत्ता पित्रा मम स्वयम् एवम् दत्तास्मि रामाय तथा तस्मिन् स्वयंवरे अनुरक्तास्मि धर्मेण पतिम् वीर्यवताम् वरम् इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये अयोध्याकाण्डे 18अधिकशततमः सर्गः।